सौराष्ट्रे सोमनादं च ॐ सौराष्ट्रे सोमनादं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकाल ओंकारमल्लेश्वरम् प्रज्वल्यां वैद्यनाथं च भाकिन्यां भीमशङ्करं हेतुबन्धेतु रामेशं नागेशं दारुकावने वाराणस्यान्तु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारं कृष्णेशं च विशालके एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति। ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय हर हर शंभो शंकरा।